यां ते चक्रुरामे पात्रे यां चक्रुमिश्रधान्ये आमे मासे कृत्यां यां चक्रु पुनः प्रतिहरामि तां यां ते चक्रुकृकवाका वचे वायां कुरिरिणि अव्यां ते कृत्यां यां चक्रु पुनः प्रतिहरामि तां यां ते चक्रुरेकशफे पशूनामुभयादति गर्दभे कृत्यां यां चक्रु पुनः प्रतिहरामि तां यां ते चक्रुर्मूलायां वलगं वानराच्चां क्षेत्रे ते कृत्यां यां चक्रु पुनः प्रतिहरामि तां यां ते चक्रुर्ग्राह्यपत्ते पूर्वाग्ना उत दुच्छित शालायां कृत्यां यां चक्रु पुनः प्रतिहरामि तां यां ते चक्रुसभायां यां चक्रुर्धिदेवने अक्षेषु कृत्यां यां चक्रु पुनः प्रतिहरामि तां यां ते चक्रुसेनायां यां चक्रुरिश्वायुधे दुदुम्बो कृत्यां यां चक्रु पुनः प्रतिहरामि तां यां ते कृत्यां कूपे वदधु श्मशाने वा निचरक्नु सत्यने कृत्यां यां चक्रु पुनः प्रतिहरामि तां यां ते चक्रुपुरुषास्ते अग्नौ सङ्कत्सुके च यां म्रोकं निर्दाहं क्रव्यातं पुनः प्रतिहरामि ताम् अपधयना जवारयना तां पतितः प्रहिन्मसि आधिरो मर्याधिरप्यः संजवाराच्चित्या यश्चकार न शशाक कर्तुशस्त्रे पादमङ्गुरिं चकार भद्रमस्मभ्यं भोगो भमगवद्भ्यः कृत्यां कृतं वलिङ्गिनं मूलिनं शपथेयम् इन्द्रस्तं हन्तु महता वधेनाग्निर्विध्यस्तस्त्वया।